స్టార్ట్. చెప్పు. My name is Anvita. My mom's name is Vidya. My father's name is Ram. My teacher's name is లౌడ్ వాయిస్ గా చెప్పమ్మా. Namaste. My name is Anvita. My mom's name is Vidya. My father's name is Ram. My teacher's name is Reguri Sarita. Today I will be telling 16th chapter. Om Shri Paramatmane Namaha. अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम् तेजः क्षमधृतिः शौचम् अद्रोहो नातिमानित भवन्ति सम्पदम् दैवी अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमत मासुचः सम्पदं दैवी अभिजातोऽसि पाण्डव द्वौ भूतसर्गलोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः असुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनाना विदुरासुराः न शौचं नापि चाचारः सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य निस्तात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहात् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशापाशशते बद्धाः कामः क्रोधपरायणाः ईहन्ते कामभोगार्थम् न्यायेनाथ सञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तिदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्यो विजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानाविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालासमावृताः प्रसक्ताः कामभोगेषु सन्ति नरकेषु च आत्मसम्भाविताः धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेन विधिपूर्वकम् अहङ्कारं बलं दर्पां कामां क्रोधं च
संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं द्विषतः क्रूरान् संसारेषु नराधमा क्षिपम्यजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि मामप्राप्य एव कौन्तेय तो यान्त्यथमां गतिम् त्रिविधं नरकस्येधं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिम् यः शास्त्रविधिमुत्सृज्य मुक्तते कामकारतः न स सिद्धिमवाप्नोति सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणं ते कार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः. Thank you. జయ గురుదత్తమ్మ. ద్వౌ భూత సర్గౌ ప్రొనౌన్సియేషన్ కొద్దిగా పోయింది అలా. మోహాద్ గృహీత్వా, దీర్ఘం ఉంది, గృహీత్వాకి దీర్ఘం ఉంది. క్షిపామ్య, అలా కొన్ని కొన్ని దీర్ఘాలని వదిలేసామమ్మా. ఓకే అమ్మా. 16th లో కూడా అనేక చిత్తా విభ్రాంతాహ అది కూడా ఉంది. చిత్తాకి ఇక్కడ దీర్ఘం రావద్దు అన్విత. అనేక చిత్త విభ్రాంతాహ మోహజాల సమావృతాహ అన్నావు అక్కడ కూడా. మోహజాల సమావృతాహ. ఓకేనా? చిన్న కరెక్షన్స్ అవి చూసుకో. మరి ఇప్పుడు మాడ్యూల్ కి రెడీ అయిపోతావుగా? Yes.